नमस्काराः सुहृदः भवतां समेषां श्रोतॄणां स्वागतम् अस्ति सिद्धान्तकौमुद्याः द्वादिप्रकरणपाठे। अद्य पञ्चदशाधिकशततमः पाठः प्रारभ्यते। विगते पाठे वनशणसम्भक्तौ इत्येतद् धातुपर्यन्तं केषाञ्चित् धातूनां रूपाणि निगदितानि साधितानि च। ततः अग्रे अद्य पाठः आरभ्यते। तथा हि अग्रे धातुरस्ति अम गत्यादिषु। अम धातुः वर्तते, तस्य अर्थः अस्ति गत्यादयः। गत्यादयः इत्यत्र गतिः आदिः येषां ते गत्यादयः इति समास विग्रहेण आदिशब्देन कः गृह्यते अर्थः इति चेत् पूर्वम् उक्तं किं कनी दीप्तिकान्ति गतिषु। अत्र गतिः अर्थः आदिः। सः आदिः केषाम् अर्थानां ततः अग्रे धातवः द्रष्टव्याः ष्टन वन शब्दे। अतः गतेः परः द्वितीयः अर्थः शब्दः, शब्दनम्। ततः अग्रे धातुस्तः वन शण संभक्तौ, अतः तृतीयः अर्थः संभक्तिः। एवं प्रकारेण एते त्रयः अर्थाः गत्यादि शब्देन बोध्यन्ते। के गतिः, शब्दः, संभक्तिश्च। एतेषु त्रिषु अर्थेषु अयम् अमधातुः वर्तते इति अमगत्यादिषु इति कथनस्य अभिप्रायः। तदेव ग्रन्थकृता लिखितं कनी दीप्तिकान्ति इत्यत्र गतेः परयोः शब्द संभक्त्योः आदिशब्देन संग्रहः। अमगत्यादिषु इत्यत्र गत्यादिषु इति पदे यः आदिशब्दः तेन आदिशब्देन गत्यतिरिक्तयोः द्वयोः अर्थयोः संग्रहः अस्ति। तौ अर्थौ स्तः एकः शब्दः अपरश्च संभक्तिः। गतिः आदिः अर्थः, ततः परः शब्दः द्वितीयः अर्थः, ततः परः संभक्तिः तृतीयः अर्थः। एवं एतेषां त्रयाणाम् अर्थानां ग्रहणं भवतु। अस्य अमधातोः रूपाणि लटि अमति अमतः अमन्ति अमसि अमथः अमथ अमामि अमावः अमामः। लिटि धातुर्लिटि लिटः स्थाने तिपि तिपः स्थाने णलादेशे धातुर्द्वित्वे पूर्वस्य अभ्यास संज्ञायां हलादिशेषे अ अम अ इत्यत्र अत आदेः इति सूत्रेण अभ्यासाकारस्य दीर्घे आ अम अ ततः सवर्ण दीर्घे सम्मेलने आम आम आमतु आमुः आमिथ आमथु आम आम आमिव आमिम। लुटि अमिता लृटि अमिष्यति लोटि अमतु लङि आडागमे आटश्च इति वृद्धौ आमत विधिलिङि अमेत आशीर्लिङि अम्यात लुङि आडागमे आटश्च इति वृद्धौ आमीत लृङि आमिष्यत। एवं अस्य धातोः रूपाणि प्रतिलकारम् एकैकम् उक्तानि। अग्रे धातवः सन्ति द्रम हम्म मीम्रि गतौ।
त्रयः धातवः सन्ति गत्यर्थकाः। तत् प्रथमः द्रम धातु, तस्य रूपाणि लटि द्रमति, लिटि दद्राम, लुटि द्रमिता, लिटि द्रमिष्यति, लोटि द्रमतु, लङि अद्रमत्, विधिलिङि द्रमेत, आशीर्लिङि द्रम्यात्, लुङि अद्रमीत। एकमेव रूपम्। अत्र अतौ हलादिर्लघो इति दीर्घो विकल्पेन न भवति, यतो हि वृद्धि, दीर्घो नहीं वृद्धि, वृद्धि विकल्पेन न भवति यतो हि तस्याः वृद्धेः निषेधः अस्ति। हम्यन्त क्षण श्वश जाग्रि निष्वेदिताम् इति सूत्रेण अकारान्तस्य मकारान्तस्य यकारान्तस्य च धातोः किञ्च अग्रे ये क्षणादयः सन्ति तेषां धातूनां अतो हलादिर्लघो इति प्राप्ता या वृद्धिः सा न भवति, निषिध्यते। अयं धातुः मकारान्तः अस्ति, द्रम धातुः। अन्त्यः अकारस्तु उच्चारणार्थः, अतः मान्तत्वात् अकारस्य वृद्धेर् निषेधे अद्रमीत् इति एकमेव रूपं भवति। लृङि अद्रमिष्यात् उक्तमस्ति, द्रमति दद्राम हम्यन्त इति न वृद्धिः अद्रमीत्। ततः हम्म धातुः अस्ति, हम्म धातोः रूपाणि लटि हम्मति, लिटि जहम्म, लुटि हम्मिता, लिटि हम्मिष्यति, लोटि हम्मतु, लङि अहम्मात्, विधिलिङि हम्मेत्, आशीर्लिङि हम्यात्, लुङि अहम्मीत्, लृङि अहम्मिष्यात्। ततः मीम्रि धातुः वर्तते ऋदित्, ऋकारस्य इति संज्ञायां लोपे मीम् इति मकारान्तो धातुः, तस्य रूपाणि लटि मीमति, लिटि मिमीम, लुटि मीमिता, लिटि मीमिष्यति, लोटि मीमतु, लङि अमीमत्, विधिलिङि मीमेत्, आशीर्लिङि मीम्यात्, लुङि अमीमीत्, लृङि अमीमिष्यत्। अयं शब्दे च मीम धातोः अर्थः शब्दः अपि वर्तते। अतः अग्रे धातवः सन्ति चमु छमु जमु झमु अदने, अदनं भक्षणं, भक्षणे अर्थे एते धातवः सन्ति। एते सर्वेपि उदिताः सन्ति। उकारस्य संज्ञायां लोपे मकारान्ताः धातवः सन्ति चम छम जम झम। प्रथमं चम धातोः रूपाणि वक्तव्यानि। तत्र सार्वधातुकेषु लकारेषु चमः अकारस्य दीर्घपिधानार्थं सूत्रं वर्तते, तत् पठनीयम्। सूत्रमस्ति ष्ठिबु क्लमु चमां शिति। दीर्घविधायकम् इदं सूत्रम्। ष्ठिबु क्लमु चमाम इति षष्ठी बहुवचनान्तं पदम्, शीति इति सप्तम एकवचनान्तं पदम्। अत्र दीर्घः इति पदम् अनुवर्तते। क्षमामष्टानां दीर्घः श्यनि इति सूत्रात्। दीर्घः पदम् अनुवर्तनीयम्। दीर्घपदश्रवणेन अचश्च इति परिभाषा उपतिष्ठते। तया परिभाषया अचः इति षष्ठ्यन्तं पदम् उपस्थाप्यते। अतः अर्थो भवति एषां ष्ठिबु क्लमु चमाम्
अचो दीर्घः। दीर्घः भवति कस्य स्थाने भवति? अचः स्थाने। यत्र दीर्घ शब्देन दीर्घः आदेशः विधीयते तत्र अचश्च इति परिभाषा उपस्थिता भवति। यत्र ह्रस्व शब्देन ह्रस्वादेशो विधीयते तत्रापि यत्र प्लुत शब्देन प्लुतादेशो विधीयते तत्रापि अचः इति षष्ठ्यन्तं पदम् उपस्थितं भवति। अतः सूत्रस्य अर्थो भवति येषाम् अर्थात् स्थिबु क्लमु चमाम त्रयाणां धातूनाम् अचो दीर्घः स्यात्। स्थिबु धातौ अच वर्तते इकारः, वकारात् प्राग्वर्ति इकारः। क्लमु धातौ अच वर्तते मकारात् प्राक् अकारः। चम धातौ अच वर्तते मकारात् प्राक् चकारात् परः अकारः। तस्य दीर्घो भवति शिति। शिति इति पदम् अस्मिन् सूत्रे वर्तते। श इति यस्य स शित्, यथा शप् प्रत्ययः शित् वर्तते। एवं अन्येपि विकरणाः ये सन्ति शनादयः तेपि शितः सन्ति। वर्जयित्वा उहु शित् नास्ति तनादिक्रियं उहु तम उ विकरणं वर्जयित्वा अन्ये शन्नादयः विकरणाः अपि शितः सन्ति। तो शिति प्रत्यये परतः किं भवति? दीर्घादेशो भवति। कस्य भवति? स्थिबु क्लमु चमाम धातूनां भवति। अत्र चम धातुः पठितः तस्य लटि लटः स्थाने इतिवादेशे कर्तरि शप् इति शपि अनुबन्धलोपे चम ति अस्याम् अवस्थायाम् अनेन सूत्रेण दीर्घः प्राप्तः। परन्तु चम धातोः दीर्घः सर्वत्र न भवति। कुत्र भवति? आङि उपसर्गे सति एव भवति। निरुपसर्गस्य चमो न भवति, आङ् भिन्नोपसर्गस्यापि न भवति। केवलम् आङि उपसर्गे सति एव धातोः दीर्घो भवति। आङि उपसर्ग योगे आ चम अति अत्र स्थिबु क्लमु चमाम शिति इति सूत्रेण आङि चम इति वक्तव्यम् इति वार्तिक सहायेन अकारस्य दीर्घो भवति आकारः। तर्हि रूपं भवति आचामति। आचम्य प्राणान् आयम्य इति अस्माभिः अहर्निशं प्रतिदिनं पठ्यते एव। तर्हि लटि किं रूपम्? आचामति। आङ् उपसर्ग पूर्वकस्यैव रूपं वक्तव्यम्। लिटि आचचाम, लुटि आचमिता, लिटि आचमिष्यति, लोटि आचामतु। आङ् पूर्वस्य रूपं पठ्यते न। शपि परे अकारस्य दीर्घे आचामतु, लङि आचामत, विधिलिङि आचामेत, आशीर्लिङि आचम्यात, लुङि आचमीत, लृङि आचमिष्यात्। उपसर्ग योगाभावे चमति इत्येव। चमति लिटि चचाम, लुटि चमिता, लिटि चमिष्यति, लोटि चमतु, लङि अचमत, विधिलिङि चमेत, आशीर्लिङि चम्यात्, लुङि अचमीत, लृङि अचमिष्यात्। एवं आङ् भिन्न उपसर्ग योगेपि तथैव। यथा वि इत्युपसर्ग योगे लटि विचमति, लिटि विचचाम, लुटि विचमिता, लिटि विचमिष्यति, लोटि विचमतु, लङि लङि व्यचम व्यचमत्। उपसर्ग योगः प्राक् ततः परः अडागमः। व्यचमत्, विधिलिङि विचमेत्, आशीर्लिङि विचम्यात्, लुङि व्यचमीत्, लृङि व्यचमिष्यत्। एवं चम धातोः रूपाणि उक्तानि। अग्रे क्षमादि धातूनां रूपाणि अग्रिमे पाठे निगदिष्यन्ते। अत्रैव भवतु पाठविरामः। ओम शान्ति शान्ति शान्ति।